हरये नमः। आनन्दरूप भगवन्नयितेऽवतारे प्राप्ते प्रदीप्तभवदङ्गनिरीयमाणैः कान्तिव्रजैरिव घनाघनमण्डलैर्द्याम् आवृण्वती विरुरुचे किल वर्षवेलाम् आशासु शीतलतरासु पयोदतोयैः आशासिताप्तिविवशेषु च सज्जनेषु नैषा करोदयविधौ निशि मध्यमायां क्लेशापहस्त्रिजगतां त्वमिहाविरासीः बाल्यस्पृशापि वपुषा ददुषा विभूतिः उद्यत्किरीटकटकाङ्गदहारभासा शङ्कारिवारि जगदा परिभासितेन मेघासितेन परिलेसितसूतिगेहे वक्षस्थली सुखनिलीनविलासि लक्ष्मी मन्दाक्षलक्षितकटाक्षविमोक्षभेदैः तन्मन्दिरस्य खलकं सकृतामलक्ष्मीम् उन्मार्जयन्निव विरेजितवासुदेव शौरिस्तुधीरमुनिमण्डलचेतसोऽपि दूरस्थितं वपुरुदीक्ष्य निजेक्षणाभ्याम् आनन्दबाष्पपुलकोद्गमगद्गदार्द्रः तुष्टावदृष्टिमकरन्दरसम्भवन्तम् देवप्रसीद परपूरुषतापवल्ली निर्लूनदात्रसमनेत्रकलाविलासिन् खेदानपाकुरु कृपा गुरुभिः कटाक्षैः इत्यादि तेन मुदितेन चिरं नुतो भूः मात्रा च नेत्रसलिलात्रितगात्रवल्या स्तोत्रैरभिष्टुतगुणः करुणालयस्त्वं प्राचीनजन्मयुगलं प्रतिबोध्यताभ्यां मातुर्गिरा ददितमानुषबालवेषं त्वत्प्रेरितस्तदनु नन्दतनूजया ते व्यत्यासमारचयितुं सहि सूरसूनुः त्वां हस्तयोरधृतचित्तविधार्यमार्यैः अम्भोरुहस्तकलहंसकिशोररम्यं जाता तदा पशुपसद्मनियोगनिद्रा निद्राविमुद्रितमथा कृतपौरलोकं त्वत्प्रेरणात् किमिव चित्रमचेतनैर्यद् द्वारैः स्वयं व्यघटि सङ्घटितैः सुगाढं शेषेण भूरिपणवारितवारिणाथ स्वैरं प्रदर्शितपथो मणिदीपितेन त्वां धारयन् स खलु धन्यतमः प्रतस्ते सोऽयं त्वमीश मम नाशय रोगवेगान्। हरये नमः। गुरुवायुरप्पा शरणं। श्रीकृष्णपरमात्मने नमः।